धौम्य उवाच शूर्यो अर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणां सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च स्कन्दो वैवरुणो यमः वैद्युतो जठरश्चाग्निरेन्धस्तेजसां धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपा यमस्तथाक्षरः संवत्सरको अश्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो वाश्च जीमूर्तो जीवनो रिया भूतास्वयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिशीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपां देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः धौम्य उवाच सूर्यो अर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणां सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च स्कन्दो वैवरुणो यमः वैद्युतो जठरश्चाग्निरेन्धस्तेजसां धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपा यमस्तथाक्षरः संवत्सरको अश्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो वाश्च जीमूर्तो जीवनो रिया भूतास्वयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिशीघ्रगः प्राणधारकः
धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपाम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः धौम्य उवाच सूर्यो अर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्यतेजश्च खं वायुश्च परायणाम् सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च स्कन्दो वैवरुणो यमः वैद्युतो जठरश्चाग्निरेन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपा यमस्तथाक्षरः संवत्सरको अश्वत्थकालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो वाश्च जीमूर्तो जीवनो रिया भूतास्वयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिशीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपाम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः धौम्य उवाच सूर्यो अर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्यतेजश्च खं वायुश्च परायणाम् सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च स्कन्दो वैवरुणो यमः वैद्युतो जठरश्चाग्निरेन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपा यमस्तथाक्षरः संवत्सरको अश्वत्थकालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो वाश्च जीमूर्तो जीवनो रिया
भूतास्वयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिवल्लोलुपः अन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिशीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपाम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः धौम्य उवाच सूर्यो अर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्यतेजश्च खं वायुश्च परायणाम् सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च स्कन्दो वैवरो यमः वैद्युतो जठरश्चाग्निरेन्धस्तेजसाम्पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपा यमस्तथाक्षरः संवत्सरको अश्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो वाश्च जीमूर्तो जीवनो रिया भूतास्वयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिवल्लोलुपः अन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिशीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपाम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः धौम्य उवाच सूर्यो अर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्यतेजश्च खं वायुश्च परायणाम् सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च स्कन्दो वैवरो यमः वैद्युतो जठरश्चाग्निरेन्धस्तेजसाम्पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः
कलाकाष्ठा मुहूर्ताश्च क्षपायमस्तथाक्षरः संवत्सरको अश्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो वाश्च जीमूर्तो जीवनो रिया भूतास्वयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिशीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपां देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः धौम्य उवाच सूर्यो अर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्यतेजश्च खं वायुश्च परायणां सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च स्कन्दो वैवरो यमः वैद्युतो जठरश्चाग्निरेन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायमस्तथाक्षरः संवत्सरको अश्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो वाश्च जीमूर्तो जीवनो रिया भूतास्वयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिशीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपां देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः धौम्य उवाच सूर्यो अर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्यतेजश्च खं वायुश्च परायणां सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च
इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्चरुद्रश्च स्कन्दो वैवरो यमः वैद्युतो जठरश्चाग्निरेन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायमस्तथाक्षरः संवत्सरको अश्वत्थकालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो वाश्च जीमूर्तो जीवनो रिया भूतास्वयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिशीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपां देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः धौम्य उवाच सूर्यो अर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्यतेजश्च खं वायुश्च परायणां सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्चरुद्रश्च स्कन्दो वैवरो यमः वैद्युतो जठरश्चाग्निरेन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायमस्तथाक्षरः संवत्सरको अश्वत्थकालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो वाश्च जीमूर्तो जीवनो रिया भूतास्वयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिशीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपां देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः
चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। धौम्य उवाच सूर्यो अर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्या पश्यतेजश्च खं वायुश्च परायणां सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च स्कन्दो वैवरो यमः वैद्युतो जठरश्चाग्निरेन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपा यमस्तथाक्षरः। संवत्सरको अश्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो वाश्च जीमूर्तो जीवनो रिया भूतास्वयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः। अन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिशीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपां देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। धौम्य उवाच सूर्यो अर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्या पश्यतेजश्च खं वायुश्च परायणां सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च स्कन्दो वैवरो यमः वैद्युतो जठरश्चाग्निरेन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपा यमस्तथाक्षरः। संवत्सरको अश्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो वाश्च जीमूर्तो जीवनो रिया भूतास्वयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः। अन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता
मनः सुपर्णो भूतादिशीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपां देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः धौम्य उवाच सूर्यो अर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्यतेजश्च खं वायुश्च परायणां सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च स्कन्दो वैवरुणो यमः वैद्युतो जठरश्चाग्निरेन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपा यमस्तथाक्षरः संवत्सरको अश्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो वाश्च जीमूर्तो जीवनो रिया भूतास्वयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिशीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपां देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः